नमो नमः मित्राणि। किं भवद्भिः कदापि दिवास्वप्नाः दृष्टाः? वृथा मनोरथान् रचयितुं कस्मै न रोचते? किन्तु कदाचित् एते वृथा मनोरथाः मनुष्याय अतीव कष्टप्रदाः भवन्ति। अद्य वयं पञ्चतन्त्रस्य एकां तादृशीमेव मनोरञ्जकां शिक्षाप्रदां च कथां श्रोष्यामः। सोमशर्मा पितुः वृथा मनोरथः। तर्हि आगच्छन्तु, कथां प्रारभामहे। पुराकाले कस्मिंश्चित् नगरे स्वभावकृपणः नाम कश्चन दरिद्रः ब्राह्मणः वसति स्म। सः भिक्षाटनं कृत्वा स्वजीवनयापनं करोति स्म। एकदा सः भिक्षायां प्रचुरं सक्तुं प्राप्तवान्। ब्राह्मणः तं सक्तुं कुम्भे पूरितवान्, तं च कुम्भं स्वखट्वायाः उपरि नागदन्ते अवलम्बितवान्। रात्रौ खट्वायां शयानः सः तं कुम्भं पश्यन् तस्य मनसि लोभः उत्पद्दितः। सः ब्राह्मणः भूत्वापि लोभस्य दुष्परिणामेषु ध्यानं न दत्तवान्। यथा हि शास्त्रेषु उच्यते, लोभात् क्रोधः प्रभवति, लोभात् कामः प्रजायते, लोभान् मोहश्च नाशश्च, लोभः पापस्य कारणम्। अर्थात लालच से ही क्रोध पैदा होता है, लालच से ही इच्छाएं जन्म लेती हैं, लालच ही मोह और नाश का कारण है, और अंततः लालच ही सभी पापों की जड़ है। ब्राह्मण के मन में भी लालच का यही बीज बोया जा चुका था। ब्राह्मणः शयानः एव चिन्तयितुम् आरब्धवान्, यदि देशे दुर्भिक्षं पतेत् तदा मम एषः सक्तुः शतद्रह्मैः विक्रीतः भविष्यति। तैः रूप्यकैः अहम् अजाद्वयं क्रेष्यामि। यदा अजानां यूथं सिद्धं भविष्यति तदा ताः विक्रीय अहं गाः क्रेष्यामि, ततः महिषीः क्रेष्यामि, तदनन्तरं च अश्वान् क्रेष्यामि। ब्राह्मणः विना किमपि कार्यं कृत्वा धनवान् भवितुं स्वप्नान् पश्यति स्म। उद्यमः, साहसं, धैर्यं, बुद्धिः, शक्तिः, पराक्रमः, षडेते यत्र वर्तन्ते तत्र देवः सहायकृत्। अर्थात मेहनत, साहस, धैर्य, बुद्धि, शक्ति और पराक्रम, ये 6 गुण जिस व्यक्ति में होते हैं, ईश्वर भी उसी की सहायता करते हैं। लेकिन हमारा ब्राह्मण तो बिना उद्यम के ही सफलता के सपने बुन रहा था। स्वप्नानाम् उड्डयनम् अद्यापि न विरतमासीत्। ब्राह्मणः अग्रे अचिन्तयत्, अश्वानां व्यापारेण मम पार्श्वे प्रचुरं सुवर्णम् आगमिष्यति। अहं चतुर्भूमिकं विशालं भवनं निर्मास्यामि। मम सम्पदं दृष्ट्वा कश्चन धनी स्वसुन्दरकन्यकायाः विवाहं मया सह करिष्यति। यस्य नास्ति स्वयं प्रज्ञाः शास्त्रं तस्य करोति किं? लोचनाभ्यां विहीनस्य दर्पणः किं करिष्यति? अर्थात जिस व्यक्ति के पास अपनी स्वयं की बुद्धि या समझ नहीं होती, शास्त्र भी उसका क्या भला कर सकते हैं। ठीक वैसे ही जैसे एक अंधे व्यक्ति के लिए दर्पण का कोई उपयोग नहीं होता। ब्राह्मण अपनी वास्तविकता भूलकर कोरी कल्पनाओं में अंधा हो चुका था। स्वप्नभवने ब्राह्मणस्य विवाहः सञ्जातः। सः अग्रे अकल्पयत्, आवाम् एकां सन्तानं प्राप्स्यावः। अहं तस्य नाम सोमशर्मा इति दास्यामि। यदा सोमशर्मा जानुभ्यां चलितुम् आरभते तदा सः क्रीडन् क्रीडन् अश्वानां खुराणां समीपं गमिष्यति। अहं क्रोधेन स्वपत्नीम् आह्वास्यामि, अयि बालं गृह्णाण। किन्तु सा कार्यव्यस्ता भविष्यति, मम वचः न श्रोष्यति। गते शोको न कर्तव्यः, भविष्यं नैव चिन्तयेत्, वर्तमानेन कालेन वर्तयन्ति विचक्षणाः। अर्थात शास्त्र कहता है कि बीती हुई बातों का शोक नहीं करना चाहिए और भविष्य की चिंता या ख्याली पुलाव बनाए बिना अपना कर्म करते रहना चाहिए और आलस्य से दूर रहना चाहिए। किन्तु इदानीं ब्राह्मणः स्वस्वप्ने एतावान् निमग्नः जातः यत् सः यथार्थतः कुपितः अभवत्। सः अचिन्तयत्, पत्न्या मम वचनम् अज्ञात्वा अहम् उत्थाय गमिष्यामि, तस्यै वेगेन पादप्रहारं दास्यामि। एतदेव चिन्तयन् चिन्तयन् ब्राह्मणः निद्रायाम् एव वेगेन आकाशे पादप्रहारमकरोत्। तस्य पादः साक्षात् खट्वायाः उपरि अवलम्बिते तस्मिन् कुम्भे अपतत्। छन्नशब्दः सह कुम्भः भग्नः जातः, सम्पूर्णः च सक्तुः ब्राह्मणस्य मस्तके मुखे च अपतत्। सक्तुना स्नातो भूत्वा यदा ब्राह्मणस्य निद्रा भग्ना जाता तदा तस्य सम्पूर्णं भवनम्, अश्वाः, सोमशर्मा च क्षणमात्रेण एव शून्यविलीनः अभवन्। तस्य पार्श्वे अवशिष्टमासीत् केवलम् एकः भग्नः कुम्भः, पश्चातापश्च। तदैव गीतायामपि कथितमस्ति यत् कर्मण्येवाधिकारस्ते मा फलेषु कदाचन।
मा कर्म फल हेतुर्भूर मा ते संगो अस्त्व कर्मणि। अर्थात भगवान श्री कृष्ण कहते हैं कि मनुष्य का अधिकार केवल कर्म करने में है, उसके फलों में नहीं। इसलिए फल की चिंता या ख्याली पुलाव बनाए बिना अपना कर्म करते रहो और आलस्य से दूर रहो। तर्हि मित्राणि, अनया कथया वयम् एतामेव शिक्षां प्राप्नुमः यत् केवलं स्वप्नदर्शनेन किमपि न भवति। तान् पूरयितुं वास्तविकजीवने परिश्रमः करणीयः भवति। सोमशर्मणः पितुः एव आकाशे भवनानि मा रचयन्तु, अपि तु स्वस्य अद्यतनं श्रेष्ठं कर्तुं कर्म कुर्वन्तु। यदि भवद्भ्यः एषा कथा संस्कृतस्य एते ज्ञानवर्धकाः श्लोकाः च रोचन्ते, तर्हि चलचित्रं लाइक् कुर्वन्तु, स्वमित्रैः सह प्रेषयन्तु, तथा एतादृशीनाम् उत्तमानां कथानां ज्ञानस्य च कृते अस्माकं यूट्यूब वाहिनीं @mmv3466 इति इदानीमेव सब्स्क्राइब कुर्वन्तु। धन्यवादः।